ॐ नमः शिवाय महागणाधिपतये नमः श्रीमात्रे नमः ॐ नमः शिवाय ॐ श्रीसायनाथाय नमः श्रीशिव श्रीपरमेश्वरस्तुतिः देवदारुवनस्तमुनिकृतम् हृषयः उचुः नमो दिग्वाससेतुभ्यं कृतान्ताय त्रिशोलिने विकटा करालाय कराल चू सर सुय विश्व ते नम कटंकटाय रुद्रा स्वाहाा वै नम <coughs> देहाय स्वयं आत्मे नील शिखंडा श्रीकंठाय नमो नमः नीलकंठाय देवाय चिताभस्मांगधारिणे त्वं ब्रह्मा सर्वदेवानां रुद्राणां नीललोहितः आत्मा च सर्वभूतानां साङ्कैः पुरुष उच्यते पर्वता पर्वतानां महामेरुर्नक्षत्राणां च चन्द्रमाः ऋषीणां ऋषीणाञ्चवशिष्टस्त्वं देवानां वास्तवस्तदा ओङ्कारस्सर्वदेवानां ज्येष्ठस्साम च वधामसु अर्याशन सिंहास्वर ग्रामीण वृषभचासी भगवान्ोकपूजि सर्वद भाव भविष्य तामे त्र पश्याम ब्रह्मणा गतिम काोदच विषादो मत वेत महे बोधुम प्रसीद परमेश महासंहारणे प्राप्ते त्वया देवकृतात्मना करं ललाटे संविद्या वह्निर्नृत्पादितस्त्वया तेनाग्निना तदा लोका अर्चि अर्चिर्भिः सर्वतोरुताः तस्मादग्नि समाहेते बहवो विकृताग्नयः कामः क्रोधच्च लोभच्च मोहोदम्भा उपद्रवः यानि चान्यानि भूतानि स्थावराणि शराणि दह्यन्ते प्राणि नस्ते तु स्वस्य मुक्तेन वयनिना अस्माकं दह्यमानानां त्राता भवसुरेश्वरा त्वं च लोकहितार्दाय भूतानि परि, परिश परिषिञ्चसि महेश्वरमहाभागा प्रभो शुभनिरीक्षका अज्ञाम अज्ञापय वयं नाधा कर्ता त वचनं तव भूतकोटिसहस्रेषु रूपकोटिशतेषु च अन्त अन्तं गन्तुम् अन्तं गन्तुं न शक्तास्म देवदेव नमोऽस्तु ते इति श्रीलिङ्गमहापुराणे पूर्वभागे देवधारुवनस्तमुनिकृतपरमेश्वरस्तुतिर्नाम द्वान्त्रिशोऽध्यायः